श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरि ओम्। अस्य श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुस्तुप् छन्दः श्रीहनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासुनुरीति शक्तिः वायुपुत्र इति कीलकं हनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धो सलीलं सलीलं यशोकवह्निं जनकात्मजायः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु उरूपात्वसुरान्तकः गुह्यं वज्रतनुः पातु जगनं तु जगद्दितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु रुद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्म च स्कन्धौ मतिमताम्बरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनकोवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकळेबरं। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेश्च शृणुयान्नरः। दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठत्स्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीयमहामनुप्रभावः इति श्री हनुमत्कवचम्।